ओके। हरि ओम। हरि ओम। हाँ सरी। श्रूयते। हम्म। तौ स्पष्ट। संतोषयां सन्तौ शीलरूपसनातनौ दाक्षिणात्येन भट्टेन पुनरेतद्विविच्यते। ಶ್ರೀಲ ರೂಪ ಗೋಸ್ವಾಮಿ ಅಂಡ್ ಸನಾತನ ಗೋಸ್ವಾಮಿ ಉಭಯೋರಪಿ ಸಂತೋಷಃ ಭವೇತ್ ಇತಿ ಉಚ್ಯತೆ. ದಾಕ್ಷಿಣಾತ್ಯೇನ ಭಟ್ಟೇನ ಪುನರೇತದ್ ವಿವಿಚ್ಯತೆ. ಪುನಃ ಏತತ್ ವಿಸ್ತಾರರೂಪೇಣ ದಾಕ್ಷಿಣಾತ್ಯೇನ ಭಟ್ಟನಾಮಕೇನ ಪುನಃ ಏತತ್ ವಿವಿಚ್ಯತೆ, ವಿಸ್ತೃತರೂಪೇಣ ವ್ಯಾಖ್ಯಾನಂ ಕ್ರಿಯತೆ इति उच्यते. तस्य आद्यं ग्रन्थनालेकं क्रान्तव्युत्क्रान्तखण्डितं पर्यालोच्यात्यपर्यायं कृत्वा लिखते जीवकः. तदन्यैः प्रायः तत् जीवगोस्वामिना यद् लिखितम् आसीत् तस्य ग्रन्थनालेकम् आद्यं ग्रन्थनालेकं खण्डितम् अन्यैः अतिक्रम्य खण्डितम्. अतः पुनः पर्यालोच्य पर्यायं कृत्वा इदानीं जीवकः लिखति इति उक्तम्. एवञ्च परमात्मप्रकरणे परमात्मा नाम कः, परमात्मा नाम कः इति अत्र इदानीं विव्रियते, इदानीं विवरणं क्रियते. यद्यपि परमात्मत्वं वैकुण्ठेऽपि प्रभोरस्ति तदपि च भगवत्ताङ्गं तत् स्यात् इत्थं जगद्गतं वाच्यम्. परमात्मत्वं कुत्र वर्तते? वैकुण्ठे प्रभुरस्ति. वैकुण्ठे भगवत्ता वर्तते, अर्थात् भगवत्तत्वं वैकुण्ठे वर्तते इति उच्यते. तस्मिन्नेव भगवत्तत्वे किं परमात्मत्वं नास्ति वा? अस्ति। अस्ति अस्ति। अतः परमात्मत्वं वैकुण्ठे यः प्रभुः अस्ति तस्मिन् प्रभौ पुनः परमात्मत्वमपि अस्ति. एवञ्च भगवत्वम् इति यदुच्यते अस्माभिः, भगवत्वं प्रति परमात्मत्वम् अङ्गम्. परमात्मत्वं यदि न भवति तर्हि भगवत्वं न भवत्येव. अतः भगवत्वस्य अङ्गभूतं वर्तते परमात्मत्वम्. अतः परमात्मत्वं वैकुण्ठे यः प्रभुः अस्ति श्रीमन्नारायणः, तस्मिन् नारायणे परमात्मत्वं वर्तते एव. तत् स्यात् इत्थं जगद्गतं वाच्यम्. एवञ्च वैकुण्ठे यः भगवान् वर्तते तत्र परमात्मत्वं वर्तते. इदानीम् अस्मिन् लोके परमात्मत्वं वर्तते वा न वा? वर्तते वर्तते। वर्तते. तत्तु कथं, कीदृशं परमात्मत्वं? जगद्गतं वर्तते इति वक्तव्यम्. जगति इदानीं परमात्मत्वं वर्तते, अर्थात् परमात्मा अत्रापि जगति वर्तते. तस्मिन् परमात्मनि यत् परमात्मत्वं वर्तते तत् कीदृशं परमात्मत्वं वर्तते, तत्र तं जगद्गतजीवनिरूपणपूर्वकं निरूपयति द्वाभ्याम् इति उक्तम्. एवञ्च परमात्मनः ज्ञानात् पूर्वं जीवो नाम कः इति जीवस्य सम्यग् रूपेण यदि परिचयं भवति तर्हि अनन्तरं परमात्मा कः, जीवस्य परमात्मनश्च कः भेदः, जीवः कथम् अल्पज्ञो भवति, परमात्मा कथं सर्वज्ञो भवति इत्येतद् ज्ञातुं प्रथमतः जीवस्य निरूपणं करणीयम्.
अतः हम्म भागवते किमुच्यते जीवस्यापि निरूपणं कृतं परमात्मनः निरूपणमपि कृतम् इति दृष्ट्या पञ्चमस्कन्धीयश्लोकः अत्र उल्लिख्यते। पञ्चमस्कन्धे किमुक्तं क्षेत्रज्ञ एता मनसो विभूतिः जीवस्य माया रचितस्य नित्याः आविर्हिताः क्वापि तिरोहिताश्च शुद्धो विचष्टेष्य विशुद्धकर्तुः क्षेत्रज्ञ आत्मा पुरुषः पुराणः साक्षात् स्वयं ज्योतिः अजः परेशः नारायणो भगवान् वासुदेवः स्वमायया आत्मनि अवधीयमानः इति वर्तते। एवञ्च क्षेत्रज्ञः एताः मनसः विभूतिः जीवस्य मायारचितस्य यः शुद्धोऽपि यद्यपि अयं जीवः अत्र व्याख्याने एव व्याख्यानमपि तेनैव लिखितं यः शुद्धोऽपि यद्यपि अयं जीवः शुद्धः यदा मायातः परोऽपि मायातः सः परः वर्तते अथापि मायारचितस्य वक्ष्यमाणस्य सर्वक्षेत्रज्ञस्य मायाया कल्पितस्य मनसः अंतःकरणस्य एताः प्रसिद्धाः विभूतिः वृत्तिः विचष्टे विशेषेण पश्यन् तत्र आविष्टो भवति सकलो असौ जीवनामा स्वशरीरद्वयलक्षणक्षेत्रस्य ज्ञातृत्वात् क्षेत्रज्ञ उच्यते इत्यर्थः इति लिखितम्। Acharya ji, हाँ I have one question. This it is this antahkaran is kalpit by Maya. Kalpit is imaginary or kalpit is real? The Maya is in this actually making it, or it is just imagined? Kalpit. The word kalpit is used, not srijati is used. यतः अत्र पुनः मायया कल्पितस्य मनसः इति उच्यते। अत्र अयम् अस्माकं सिद्धान्तः न, अन्यैः एवमुच्यते इति एव। यतः जीवगोस्वामी वर्तते चैतन्यप्रभूणां सिद्धान्ते जीवः नित्यः, जीवोऽपि कल्पितः न। Antahkaran kalpitah asti. नैव अन्तःकरणमपि नैव कल्पितम्। अन्तःकरणं नाम मनः। मनः अनादिकालतः मनः वर्तते एव। मनसि संस्काराः भवन्ति। Then why this word kalpita is कल्पिता मीन्स अत्र कल्पितः मीन्स अंत मायया परिकल्पितस्य कल्पितस्य मनसः इति अत्र लिखितं, परन्तु माया नाम किम्? अस्माभिः इदानीं माया नाम ईश्वरीय इच्छा, ईश्वरीय शक्तिः इति यदि स्वीक्रियते तर्हि सर्वं सृजति स एव भगवान् स्वकीयया इच्छया सर्वं सृजति। अतः मायया परिकल्पितस्य इत्यस्य स्वकीयया इच्छया भगवान् एव मनः सृष्टवान् इत्यर्थः। अद्वैते एवम् उच्यते माया परिकल्पितं नाम यद् अद्वैतवासना वर्तते अत्र माया परिकल्पितं नाम तत्र उच्यते मया ह्यः तदेव उक्तम् अविद्यायाः परिणामः अन्तःकरणम् इति तेषां वादः, अथवा अविद्या कार्यम् अन्तःकरणम्। शुद्धे तस्मिन् अन्तःकरणे चैतन्यं प्रतिफलितो भवति। प्रतिफलितस्य चैतन्यस्यैव जीव इति नामधेयम्। अर्थात् प्रतिबिम्बीभूतस्य चैतन्यस्य जीवः इति व्यवहारः। एवञ्च प्रतिबिम्बोऽपि तत्र कल्पितः। मायया कल्पितम् अथवा मायायाः अविद्यायाः
कार्यं भवति अन्तःकरणं तत्र प्रतिबिम्बीभूतं चैतन्यं तादृशप्रतिबिम्बीभूतस्य चैतन्यस्य जीवत्वं जीव इति व्यवहारः एवञ्च एकः एव एक एव चेतनः वर्तते सर्वत्र व्याप्तः परन्तु अविद्यायाः परिणामभूतम् अन्तःकरणं यद्वर्तते तदन्तःकरणं पुनः बहु वर्तते तेषु अन्तःकरणेषु एकस्यैव चैतन्यस्य बहवः प्रतिबिम्बाः समुत्पद्यन्ते अतः बहुजीववादः जीवाः बहवः भवन्ति इति अद्वैतिभिः तथा उच्यते अत्र अस्माभिः तथा न उच्यते अत्र इदानीं क्षेत्रज्ञ एता मनसो विभूतिः जीवस्य मायारचिताः इति अत्र श्लोके यद्यपि वर्तते श्लोके किं श्लोके जीवस्य विभूतिः विविधभवनरूपा एताः वृत्तिः मायारचिताः इति श्लोके एव वर्तते अतः मायया नाम माया इति प्रकृतेरपि उच्यते एवञ्च मायया हरिप्रेरितया प्रकृत्या रचिताः निर्मिताः इत्यर्थः यतः मायान्तु प्रकृतिं विद्यात् मायिनन्तु महेश्वरम् इति श्रुतिर्वर्तते एवञ्च माया नाम प्रकृतिः माया रचिताः इत्यस्य प्रकृत्या रचिताः इत्यर्थः एवञ्च जाग्रत्स्वप्नयोः आविर्हिताः जीवस्य अनुभवारूढत्वेन प्रकटाः क्वापि सुप्त्यवस्थायां तिरोहिताः बहवः चेष्टाः वृत्तिः अस्माकं मनसि जाग्रदवस्थायां सम्भवन्ति स्वप्नावस्थायामपि वृत्तिः व्यापाराः अस्माकं मनसि एव सम्भवन्ति इदं तु मनः मायया रचितम् अर्थात् प्रकृत्या सृष्टम् यतः अस्माकं सिद्धान्तः कथम् अस्ति प्रकृतिः वर्तते प्रकृतेः महत्तत्वम् उत्पद्यते महत्तत्वात् अहङ्कारतत्वम् उत्पद्यते अहङ्कारतत्त्वे त्रयः भागाः सात्विकः राजसः तामसः इति तदेव आहङ्कारिक किं तैजसभागः तैजसभाग अहङ्कार तैजसभागः अहङ्कारतत्त्वे अहङ्कारतत्त्व वैकारिक अहङ्कारः तामसिक अहङ्कारः सात्विक अहङ्कारः एवञ्च तामस अहङ्कारः यः वर्तते तस्मादेव पञ्चभूतसूक्ष्मानां समुत्पत्तिः रूपरसगन्धशब्दस्पर्शाणाम् अनन्तरं तस्मादेव पञ्चभूतानाम् आविर्भावः तद्वदेव वैकारिक अहङ्कारः इति यदुच्यते तेन अहङ्कारेण तद्भागेनैव दश इन्द्रियाणाम् उत्पत्तिः इति उच्यते तेजोभागेन पुनः देवतानां शरीराणि उत्पद्यन्ते मनसश्च एवञ्च प्रकृतिविकारः एव महत्तत्वं महत्तत्वाद् अहङ्कारः जायते अहङ्कारादेव अहङ्कारतत्त्वस्य विभागः एव भवति इदं मनः अतः मायारचिताः वृत्तिः काः वृत्तिः मनसि या वृत्तिः वर्तन्ते ताः सर्वाः अपि वृत्तिः मायया रचिताः अर्थात् प्रकृत्या रचिताः यतः इदं मनः एव प्रकृत्या रचितं वर्तते अतः वृत्तिश्च मायया रचिताः इति उच्यन्ते
एवञ्च प्रकृत्या रचिताः निर्मिताः माया नाम प्रकृतिः इत्यर्थः। एवञ्च जाग्रत्स्वप्नयोः आविर्हिताः जीवस्य अनुभवारूढत्वेन प्रकटाः। क्वापि सुप्त्यवस्थायां तिरोहिताः Rotas. शुद्धस्य तद्दर्शनेन विकारशून्यः विचष्टे। तत्र शुद्धः कश्चन वर्तते। कुत्र? मनसि जीवः वर्तते, तथैव शुद्धोऽपि वर्तते। कः? भगवान् वर्तते। शुद्धः तद्दर्शनेन केवलं दर्शनं करोति, विकारशून्यः विचष्टे। तस्य कोऽपि विकारः न भवति, सः विकारशून्येन विचष्टे इत्यस्य किम् अर्थः? सः केवलं साक्षित्वेन पश्यति। अविशुद्धकर्तुः, विशुद्धकर्तुः न, अविशुद्धकर्तुः वृत्तिसम्बन्ध अर्थात् वृत्तिः, या वृत्तिः वर्तते तस्य सम्बन्धः अस्माकं मनसि यः भगवान् वर्तते तस्य वृत्तिसम्बन्धः नास्ति। जागृतावस्थायामपि मनसि या वृत्तीः सम्भवन्ति तासां वृत्तीनां सम्बन्धः जीवस्य भवति, परमात्मनः न भवति। केवलं साक्षिरूपेण सर्वं सः पश्यति। तदेव नवम अध्याये भगवद्गीतायां तदेव उक्तमस्ति। अतः अत्र मानसिकवृत्तिः याः वर्तन्ते, एवञ्च तत्सम्बन्धः, तत्सम्बन्धेन विकारवान् भवति कः? जीवः। एवञ्च विकारवतः कर्तुः जीवस्य मनसः विभूतिः। तदेव उच्यते जीवस्य माया रचिताः अनित्याः आविर्हिताः क्वापि तिरोहिताश्च शुद्धो विचष्टे हि अविशुद्धकर्तुः। शुद्धः भगवान् वर्तते, सः विचष्टे, केवलं पश्यति। जीवस्य मनसः विभूतिः अर्थात् जीवस्य मनसः जीवसम्बद्धं वर्तते मनः। यतः मनः कुत्र वर्तते? जीवे वर्तते। एवञ्च जीवस्य सम्बद्धं मनः वर्तते, तत्र वृत्तीः आविर्भवन्ति। एवञ्च वृत्तीनां सम्बन्धः जीवस्य भवति। अतः जीवः चेष्टते। परन्तु भगवान् किं करोति? तत्रैव भगवान् अपि अस्ति, परन्तु सः किमपि न करोति। तस्य सम्बन्धो नास्ति, वृत्तीनां सम्बन्धो नास्ति, केवलं सः पश्यति। तदेव श्रुतौ उक्तं द्वासु पर्णा सयुजा सखाया समानं वृक्षं परिशस्व जाते तयोरन्यः पिप्पलं स्वाद्वत्ति अनश्नन्नन्यो अभिचाकचीति इति। अतः तयोरन्यः पिप्पलं स्वादु अत्ति। स्वादु पिप्पलं कः अत्ति? जीवः अत्ति। अनष्टन् अन्यः अभिजाकशीति इत्यादि प्रमाणसूचकः हि शब्दः। एवञ्च क्षेत्रज्ञ एता मनसो विभूतिः जीवस्य माया रचिताः नित्याः आविर्हिताः क्वापि तिरोहिताश्च शुद्धो विचष्टे हि अविशुद्धकर्तृ इति उक्तम्। अनन्तरम् इदानीं क्षेत्रज्ञो नाम कः इति क्षेत्रज्ञं विशिनष्टि। आत्मा सर्वव्यापी जीवन्तर्यामि च इदानीम् उच्यते। एवञ्च क्षेत्रज्ञः कः भवति? भगवानेव क्षेत्रज्ञः भवति मुख्यतः। यतः क्षेत्रज्ञः आत्मा यच्चाप्नोति यदा दत्ते इति श्रुतिः वदति। सर्वत्र व्याप्तिः यस्य वर्तते सः आत्मा भवति। एवञ्च आत्मा इत्यस्य सर्वव्यापी जीवान्तर्यामि च, जीवेपि अयमात्मा वर्तते। यतः सः आत्मा भगवान्
सः विभुः महान्तं विभुम् आत्मानम् इति श्रुतिः वर्तते। अतः महान्तं विभुम् आत्मानम् इति उक्तम्। अतः क्षेत्रज्ञः आत्मा इत्यस्य सः महान् विभुः इत्यर्थः। पुरुषः इति भगवन्तम् उद्दिश्य एव उक्तं। पुरुषेते इति पुरुषः अथवा पूर्षु शेते इति पुरुषः। सर्वत्रापि पुरुषाणां देहेषु शेते, अपि च जीवेषु च अयं शेते अंतर्यामी रूपेण नियामकत्व रूपेण तत्रापि वर्तते भगवान्। अतः सः पुरुषः भवति। अधिपश्च इति सः प्रोक्तः। पुरुषः पूरुषु स्थितेः, पूरुषु स्थितेः एव अयं पुरुषः अधिपः सः। पुराख्येष्वेव देहेषु हृत्पुर्यपि वसत्यसौ इति श्रुतिर्वर्तते। पुराख्येष्वेव देहेषु, देहः पुरम् इति उच्यते। एवञ्च पुराख्ये देहे कः भवति? भगवान् भवति। अपि च हृत् हृत् वर्तते, अस्माकं मनः वर्तते। मनः अपि पुरः इति उच्यते। एवञ्च मनसि अपि भगवान् वर्तते। मनसि जीवः वर्तते, जीवे भगवान् वर्तते, देहे भगवान् वर्तते, मनसि च भगवान् वर्तते। परन्तु मनसि या वृत्तिः भवन्ति तासां वृत्तीनां सम्बन्धः भगवतः नास्ति, केवलं जीवस्य। हाँ हाँ, मन में भी भगवान का वास है और देह में भी वास है, ये पहली बार सुना। मन की वृत्ति में भगवान का वास नहीं है, पर मन में कैसे भगवान? हम्म, तो मन में कैसे? देहे देहे सर्वत्र वर्तते किल। हाँ हाँ सर्वत्र वर्तते नाम मनसि अपि वर्तते, हाँ घ्राणे हाँ, वर्तते, चक्षुषि वर्तते, सर्वत्रापि वर्तते। सर्वत्र। हाँ ततः सर्वत्र व्याप्तः इत्युक्ते सर्वत्रापि वर्तते एव, तत्र चिन्ता नास्ति अस्माकम्। अतः अत्र उच्यते क्षेत्रज्ञः आत्मा पुरुषः पुराणः इति उक्तम्। पुरम् अनति इति पुराणः, साक्षात् अनन्तरं पुरम् अनति जानाति इति पुराणः। सम्यक् जीवदेहं जीवं जानाति सः, अत एव पुराणः इति उच्यते। पुरम् अनति इति पुराणः। साक्षात् स्वयं ज्योतिः इति उच्यते। साक्षात् अनन्य अधीनतया स्वयं ज्योतिः सः भगवान् सप्रकाशः। अनन्तरम् अजः परेशः, सः अजः अजो नित्यश्च श्रुतोऽयं पुराणः इति भगवद्गीतायाम् एतदेव उक्तम्। अजः इत्यस्य अर्थः कः? केनापि न जायते इति अजः। अच्छा। अजः न जायते इति अजः, हम्म, कदापि न जायते। चतुर्मुखब्रह्मा वर्तते, चतुर्मुखब्रह्मणः अजः इति नामधेयं वर्तते। सः पुनः भगवतः सकाशात् उत्पन्नो भवति, अतः हम्म, सः अजः इति उच्यते। अ इति ब्रह्मा इति एकाक्षरकोशे अकः प्रविसम्भूम एतेषाम् अक्षराणां भगवद्वाचित्वम् इति एकाक्षरकोशे वर्तते। अतः अ इत्यस्य भगवान् इत्यर्थः। हम्म, अस्मात् जातः, भगवतः सकाशात् जातः कः? चतुर्मुख ब्रह्मा, हाँ। अतः अजः इति तस्य नामधेयम्। अ क प च अक अक भ, अक अक भगवान हम्म, हम्म, इति वर्तते। अ हम्म। से भी भगवान, क से भी भगवान। हाँ हाँ, सर्वस्यापि बहूनाम् सर्वस्य। अक्षराणां भगवान् इत्येव अर्थः वर्तते अक्षरस्य। अकवि अकः प्रविसम्भूम, प्रविसम्भूम इति एकाक्षरकोशे एतेषाम् अक्षराणां
भगवद्वाचित्वम् इति उक्तम्। अकः अकय प्रविसम्भूम सकहाः भगवद्वाचकाः इति वर्तन्ते। सखः एते शब्दाः। सखः। अतः अस्मात् जातः भगवतः सकाशात् उत्पन्नः चतुर्मुखब्रह्म हम्म, हम्म, नाभिकमलमध्ये समुत्पन्नः, हम्म, अतः अजः इति तस्य नामधेयम्। हम्म, पुनः अजः इति तस्य कुतः नामधेयम्? भगवन्तं विहाय अन्यस्मात् पुरुषात् नैव समुत्पन्नः, न हम्म, जायते, सः अजः। हम्म, भगवन्तं विहाय अन्यस्मात् पुरुषात् अस्य उत्पत्तिर्नास्ति, अतः अजः इति उक्तम्। अजः। परन्तु भगवतः श्रीकृष्णस्य नारायणस्य अजः इति कुतः अर्थः? न जायते इति अजः। कस्मादपि पुरुषात् भगवान् न जायते, सः नित्यः अजो नित्यः शाश्वतोऽयं पुराणो इति वर्तते। अतः केनापि न जायते इति अजः। अनन्तरं आचार्य जी, हाँ, बकरी जो होती, बकरी को भी अजह ही कहते हैं ना? हाँ, बकरी, गोट, गोट, हाँ, यस यस, GOAT, उसको भी अजह ही कहते हैं ना? हाँ हाँ हाँ, उसका करेक्ट। क्या कारण है? उसका क्या हाँ कारण है? हाँ उसका क्या कारण है उनको एक गोट को अजह कहने का क्या कारण है? ब्रह्मा जी का अजह, आपने बताया, भगवान का बताया, हाँ हाँ हाँ, चतुर्मुख ब्रह्मा को बताया ना। बताया। हम्म, लेकिन बकरी को अजह क्यों कहते हैं? बकरी को, गोट को अजह क्यों कहते हैं? गोट को रूढ़ि शब्द है। रूढ़ शब्द, अच्छा। रूढ़ि शब्द। तत्र एतन्नास्ति, किं नास्ति? तत्र पुनः योगः नास्ति, योगः नैव आश्रियते, न जायते इति तदा नास्ति। हम्म? भगवद्गीतायां भगवान् पुनः अजः इत्येव भवति किल। हम्म, गीतायां तदेव उक्तं किल, यो माम् अजमनादिं च वेत्ति लोकमहेश्वरम् इति वर्तते। अजोपि न सन्न हि जा आत्मा। न हि जातो न जायेऽहं न जनिष्ये कदाचन, क्षेत्रज्ञः सर्वभूतानां, क्षेत्रज्ञः सर्वभूतानां तस्मादहमजः स्मृतः इति भारते वर्तते। अतः ब्रह्मा विष्णुः अपि शिवोऽपि अजः इति उच्यते। हम्म? हम्म, हम्म। हरे राम। हम्म। अतः अत्र साक्षात् स्वयं ज्योतिः अजः परेशः इत्यादिकं सर्वम् उक्तम्। अतः अजः नाम कः? भगवान् एव। न हम्म, कस्मादपि न जायते इति अजः। अयं बकरी वर्तते, सोऽपि अजः, परन्तु अजगतौ इति धातुः वर्तते।
अच्छा। अजति अजति गच्छति इति अजः तावदेव एवं बुद्धिमान्द्येन सर्वत्र गच्छति अतः अजः इति उक्तम्। केवलं गच्छति सः अजः। अनन्तरं अजोनित्य तदुक्तं परेशः इति वर्तते। परेशां ब्रह्मादीनामपि सः ईशः अतः सः परेशः भवति। परेश- अनन्तरं नारायणः वर्तते। कः सः? क्षेत्रज्ञात्मा पुरुषपुराणः साक्षात् स्वयं ज्योतिरजः परेशः। कः? भगवान् वासुदेवः नारायणः। नाराः निर्दुष्टाः वेदाः। नारा इत्यस्य अर्थः कः? अर इत्यस्य संस्कृतभाषायां दोषः इत्यर्थः। न विद्यन्ते अराः दोषाः यस्मिन् तत् नारं वेदजन्यज्ञानं तदाश्रयः। विषयत्वेन तदाश्रयः नारायणः। अराः न भवन्ति इति नाराः गुणाः इत्यर्थः। नाराः नाम गुणानाम् अयनः आश्रयः भवति अतः नारायणः इति वक्तुं शक्यते। नारायणम अस्य सह वो भी होता है नारायण का एक। नारायण इत्यस्य नारायणः नारा अथवा नाराः नाम निर्दुष्टाः वेदाः वेदैः ईयते ज्ञायते इति नारायणः। नाराः नाम आपः आपो नारा इति प्रोक्ताः। आपो वै नरसूनवः अयनं तस्यतः पूर्वं तेन नारायण स्मृतः इति स्पष्टमुच्यते। अतः नाराः आपः अयनं पूर्वम् अर्थात् समुद्रमध्ये पूर्वं भगवान् लक्ष्म्या साकं शेषशय्यायां स्थितः। अतः जलम् अयनं तस्य पूर्वं निवासस्थानम् अतः सः नारायणः। यदा हि सलिलत्वेन प्रकृतिर्व्याप्य तिष्ठति तदा तस्यां परो विष्णुः एको द्रष्टा व्यवस्थितः इति वर्तते। अतः साक्षात् स्वयं ज्योतिरजः परेशो नारायणो भगवान् वासुदेवः। भगवान् सः अर्थात् षड्गुणैश्वर्यसम्पन्नः। भगः नाम देवानां षड्गुणाः अस्य नियम्यतया अस्ति इति भगवान्। देवेषु ये षड्गुणाः सन्ति तेषाम् अयं नियामकः वर्तते। अतः नियम्यतया षड्गुणाः अस्ति इति भगवान्। वैशेष्ये ऐश्वर्यादिगुणैः षड्भिः सामग्र्यात् सर्वदेवताः भगवत्शब्दवाच्याश्च साक्षात्तु भगवान् हरिः इति। साक्षात् भगवान् नाम मुख्यरूपेण षड्गुणैश्वर्यशालित्वं श्रीमन्नारायणे वर्तते। हरो वर्तते, कृष्णे वर्तते, अन्यत्र नास्ति इति। ऐश्वर्यस्य समग्रस्य धर्मस्य यशसः श्रियः ज्ञानविज्ञानयोश्चैव षण्णां भग इति इङ्गना इति वर्तते। उत्पत्तिञ्च विनाशञ्च भूतानामगतिं गतिं वेत्ति विद्याम् अविद्यां च षण्णां भग इति ऋणा इति वर्तते। एतत् सर्वम् अपि कुत्र वर्तते? भगवति वर्तते, कृष्णे नारायणे। अतः सः भगवान् भवति। वैशेष्येऽपि एतदेव उक्तम्। ऐश्वर्यादिगुणैः षड्भिः सामग्र्यात् सर्वदेवताः भगवच्छब्दवाच्याश्च साक्षात्तु भगवान् हरिः इति। निरपेक्षं तु सामग्र्यं तस्य सर्वाधिकं यतः। अनन्तरं वासुदेवः इति उच्यते। भगवान् वासुदेवः। वासुदेवः इति कुतः? वसतीति वा वासुः। वसतीति वासुः। सर्वत्र भगवान् वसति किल, अतः वासुः इति उच्यते। अनन्तरं वसनिवासे इत्यस्माद् उण् प्रत्ययः। दीव्यति इति देवः। दीव्यति क्रीडति इति देवः। दिवक्रीडायां धातुः। दीव्यति इति देवः। वासुश्चासौ देवश्च वासुदेवः।
सर्वत्र वसति क्रीडाञ्च करोति अतः सः वासुदेवः सृष्टिस्थितिसंहारनियमनज्ञानाज्ञानबन्धमोक्षप्रदत्वं वर्तते अतः वासुदेवः इति उच्यते। वासुश्चासौ देवश्च वासुदेवः अथवा वासनाद् वासुदेवोऽसि वासितन्ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते इति अयं तु श्लोकः अत्यन्तं प्रसिद्धः। सर्वत्र वसन्नसो वासुदेवः किमिति सर्वैर्न दृश्यते। भगवद्गीतायामपि अयमेव प्रश्नः कृतः। मया ततमिदं सर्वम् इति उक्तम्। मया ततमिदं सर्वम् अहं सर्वत्र व्याप्तोऽस्मि इति कृष्णः उक्तवान्। एवं चेत् अत्र वर्तते वा? वर्तते, तत्रापि वर्तते। किमिति न दृश्यते, तस्य दर्शनं कुतः न जायते। यदि अत्रापि भगवान् वर्तते चेत् द्रष्टुं कुतः न शक्यते इत्युक्तं चेत् गीतायां तदेव उक्तम्। किमुक्तवान् गीतायां नवमाध्याये गीतायां सर्वत्र अहमस्मि परन्तु अव्यक्तमूर्तिना इति उक्तम्। अव्यक्तरूपेण अहमस्मि, व्यक्तरूपेण न। अतः मया ततमिदं सर्वं जगत् अव्यक्तमूर्तिना मत्स्थानि सर्वाणि भूतानि न चाहं तेष्वस्थिता इति सः भगवान् वदति। अतः यद्यपि सर्वत्र व्याप्तः तथापि व्यक्तरूपेण न वर्तते, अव्यक्तरूपेण भगवान् वर्तते। अतः सः वासुदेवः इति उच्यते इति। सर्वत्र वसन्नसौ वासुदेवः तदेव उक्तम्। अत्र उच्यते वासुदेवः स्वमायया आत्मन् व्यवधीयमानः। सर्वत्र यदि वर्तते तर्हि कुतो वा अस्माकं दृष्टिगोचरो न भवति इति चेत् स्वमायया, तदेव उक्तं स्वमायया। स्वमायया इत्यस्य अत्रापि एवमेव, स्वमायया नाम स्वेच्छया। इच्छा माया इति प्रोक्ता। माया नाम भगवदिच्छा, सैव अस्माकं मते माया इति उच्यते। अद्वैतिभिः या माया उच्यते अनाद्यवच्छिन्ना अनिर्वाच्य भगवदधीना जीवाच्छादिका इत्यादिकं सर्वम् उच्यते। अनिर्वचनीया माया इति ज्ञाननिवृत्त्या अनिर्वचनीया माया इति उच्यते। तन्नोच्यते अस्माभिः माया नाम अत्र ईश्वरीय इच्छा। एवञ्च मायया स्वमायया, अतएव उक्तं स्वमायया। स्वस्यैव माया वर्तते, इच्छा वर्तते। स्व इच्छया स्वेच्छया आत्मन् स्वस्मिन्नेव व्यवधीयमानः तिरोहितत्वेन स्थितः सः। अतः सर्वेषां दर्शनगोचरो सः दृष्टिगोचरो न भवति। तिरोहितत्वेन रूपेण वर्तते स्वस्मिन्नेव सः। जीवदृष्टेः तिरोहितः तदेव उक्तं गरुडपुराणे, तदेव उच्यते गरुडे। स्वात्माधारः स्वेच्छैव जीवदृष्टेः तिरोहितः क्षेत्रज्ञ इत्युच्यते विष्णुः जीवस्तः पुरुषोत्तमः। अतः स्पष्टतया उक्तं जीवस्तः पुरुषोत्तमः क्षेत्रज्ञः इति उच्यते इति। अतः जीवे तिष्ठति जीव क्षेत्रज्ञ आत्मा पुरुष पुराण साक्षात् स्वयं ज्योतिरजः परेण नारायणो भगवान् वासुदेवः स्वमायया आत्मन् व्यवधीयमानः। एतत् सर्वम् उक्तम्। एतदत्र उल्लिख्यते जीवगोस्वामिना। किमुच्यते अत्र? क्षेत्रज्ञात्मा पुरुषपुराण साक्षात् तद् उक्तम्। एवञ्च सकल्वसौ जीवनाम स्वशरीरद्वयलक्षणक्षेत्रस्य ज्ञातृत्वात् क्षेत्रज्ञ उच्यते इत्यर्थः। तदुक्तं भागवते इति वृत्तम्। एवञ्च अत्र स्वशरीरद्वयलक्षणक्षेत्रस्य ज्ञातृत्वात् क्षेत्रं जानाति इति क्षेत्रज्ञः इति सामान्यविग्रहवाक्येन क्षेत्रं कः जानाति? जीवोऽपि जानाति।
अतः अप्राधान्येन रूपेण क्षेत्रज्ञशब्दवाच्यत्वं जीवेपि वर्तते इति जीवगोस्वामी वदति अत्र। यतः भगवद्गीतायां 13 अध्याये किमुच्यते? इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। यच्क्षेत्रं यच्च यादृक्च यद्विकारि यतश्च यत् इति तत्क्षेत्रं समासेन इति उक्तं तत्र। एवञ्च इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। शरीरं जानाति वा न वा? जानाति जीवः, अतः क्षेत्रज्ञः। मनः जानाति वा न वा? मनसः वृत्तिः जानाति वा न वा? जानाति, अतः क्षेत्रज्ञः इति तस्यापि अप्राधान्येन क्षेत्रज्ञशब्दवाच्यत्वं जीवस्य। तावदेव तदेव उच्यते स्वशरीरद्वयलक्षणक्षेत्रस्य ज्ञातृत्वात्। यया सम्मोहितो जीवः आत्मानं त्रिगुणात्मकं परोऽपि मनुते अनर्थं तत्कृतं चाभिपद्यते इति। अतः उत्तरत्र एतदेव वर्तते। भागवत प्रथमस्कन्धे एतदुक्तं यया सम्मोहितो जीवः आत्मानं त्रिगुणात्मकं परोऽपि मनुते अनर्थं नारद व्यास संवाद। नारद व्यास संवाद। एवं भागवतं प्रथमस्य नारद व्यास संवाद प्रथमस्कन्धे वर्तते। तदेव उक्तं तस्य मनसः कीदृशतया माया रचितस्य तत्र जीवस्य जीव उपाजितया जीवतादात्म्येन रचितस्य। जीवतादात्म्येन जीव उपाजितया ततश्च तत् तया उपचर्यमाणस्य इत्यर्थः। ततश्च कीदृशस्य अविशुद्धं भगवत् बहिर्मुखं कर्म करोति इति तादृशस्य। विशुद्धं न अविशुद्धं। कीदृश विभूतिः नित्याः अनादितः एव अनुगताः। तत्र च कदा कीदृशीः इत्यपेक्षायामाः जाग्रत्स्वप्नयोः आविर्भूताः सुषुप्तौ सुरोहिताश्च एतदुक्तम्। अर्थात् जीवः मनसि जीवस्य मनसि वृत्तिः सम्भवन्ति किल, नानाविधव्यापाराः सम्भवन्ति। अनादिकालतः जीवस्य मनसि संस्काराः भवन्ति। संस्कार उद्बोधवशात् बहवः व्यापाराः सम्भवन्ति। तान् संस्कारान् स्वीकृत्य एव भगवान् सुषुप्त्यावस्थायां न स्वप्नावस्थायां भगवान् एव स्वप्नादिकं सृजति। एवञ्च अयं स्वप्नपदार्थः कीदृशरूपः स्वप्नपदार्थः? स च स्वप्नपदार्थः संस्काररूपः। संस्कारैरेव तत्र पदार्थान् संस्कारमयान् पदार्थान् सृष्ट्वा जीवाय दर्शयति भगवान्। अतः स्वप्नः सत्यमित्येव उच्यते अस्माभिः। स्वप्नस्य मिथ्यात्वं न वदामः। स्वप्ने यः घटः वर्तते सः घटः वासनारूपः संस्काररूपः। पदार्थस्य उपादानं किं? तत्र संस्कारः। एवञ्च संस्काररूपः घटः। तादृशघटमेव सः पश्यति, न पुनः बाह्ये विद्यमानः यः घटः वर्तते सः घटः स्वप्ने अस्माकं मनसः अन्तः नैव प्रविशति, स्थलमेव नास्ति। परन्तु बाह्ये विद्यमानः अयमेव घटः अत्र वर्तते इति यदि ज्ञायते तर्हि भ्रान्ति। अयं घटः
स्वप्नपदार्थः घटः यः वर्तते स तु घटः वासना विकारः अस्माकं मनसि अनादिमनसि स्थिताः संस्काराः यद्यद् वस्तु वयं पश्यामः यद्यत् शृणुमः वयं यस्य यस्य पदार्थस्य स्पर्शं कुर्मः एवं ज्ञानेन्द्रियेण ये अस्माकम् अनुभवाः ये अनुभवाः अस्माकं समुत्पन्नाः तैः अनुभवैः कोटिसङ्ख्याकाः संस्काराः समुत्पद्यन्ते ते सर्वेपि संस्काराः अस्माकं मनसि एव वर्तन्ते भगवान् रात्रौ किं करोति स्वप्नावस्थायां केचित् संस्कारान् कांश्चित् संस्कारान् स्वीकृत्य तत्र पदार्थरूपेण तत्र स्थाप्य अस्माकं प्रति दर्शयति वयं संस्कारमयान् रथतुरगादीन् अश्वादीन् दृष्ट्वा वयं सन्तोषम् अनुभवामः कदाचित् दुःखमपि अतः ते पदार्थाः संस्कारमयपदार्थाः अत एव सृष्टिकर्ता भगवान् उपादानं कारणं वर्तते वा वर्तते अधिकरणं वर्तते वा मनः एव अधिकरणम् एवञ्च मनः अधिकरणं भवति तस्मिन् आश्रये संस्काराः तत्रैव आसन् तान् संस्कारान् स्वीकृत्य स्वेच्छया भगवानेव तत्तज्जीवस्य पूर्वकर्म अनुसृत्य तत्तज्जीवयोग्यताम् अनुसृत्य स्वप्नपदार्थान् सृजति अस्माकम् इच्छानुसारेण स्वप्नपदार्थाः न दृष्टिगोचराः भवन्ति मम स्वप्नकाले मम अहं राजा भवेयम् इति अहं चिन्तयित्वा यदि रात्रौ निद्रां करोमि स्वप्ने अहं गर्दभः भूत्वा तत्र चरामि अतः अस्माकं सामर्थ्यं नास्ति तत्र नास्ति भगवान् एव स्वप्नपदार्थान् सृष्ट्वा दर्शयति च तत्सामर्थ्यम् ओम सन्ध्ये सृष्टिराहहि ओम न तत्र रथाः न गजाः रथान् गजान् सृजति का भगवान् एव सृजति दर्शयति च जीवाय इत्युच्यते अतः अत्र तत्र च तदेव उक्तं जाग्रत्स्वप्नयोः आविर्भूताः सुषुप्तौ तिरोहिताः इति उक्तम् Acharya ji, it's 3:30 now. Okay, stop. We will stop now. So, recording will be saved in your device or it will be in mine? No, I don't know. I will check. It is getting recorded. I'll check if it is stored in mine. Then I have to share with Padmavati Mata ji. You said. Okay. Yes. आप उनका नंबर मुझे भेज दीजिएगा आचार्य जी. Okay. और एक और बात था वो लेटर आचार्य जी अभी तक आया नहीं है लेटर आपने जो देना. Okay. Because nobody is here to type now. That's why I'm thinking. That is the problem. Acharya ji, that letter has to be just copy pasted. No need to type. No one has to type. Letterhead आवश्यकं किल? हाँ, लेटर हेड में उसको सीधा एज इट इज करके भेज देना है बस. प्रिंट लेटर भी आप ही टाइप कर सकता है. अच्छा, लेटर हेड बनाना है. आपके पास लेटर हेड था ना, आपने कहा था. नहीं, वो लेटर हेड है बहुत स्मॉल है इसलिए. अच्छा, इसी तरह का लेटर हेड को बनाना है. अच्छा. हाँ, आप ही लेटर हेड बना दो. ठीक है. वो लेटर हेड क्या करना है मैं बोलता हूँ. जी. ओके, बताइए. जी. श्री वेदव्यास संस्कृत
SAMSKRITA संस्कृत Sanskrit and dash. Sanskrit dash Samskrita. Samskriti. Samskriti means culture. SAMSKRITA संस्कृति हाँ Kriti dash kala. कला Yes, KAL कला kala. Kala means हाँ art. Kala यस Kendram. केंद्र Hmm. मैं इसको टाइप भी कर लेता हूँ अच्छे से ताकि मेरे पास रहेगा श्री वेद व्यास Hmm. तीर्थ ना Hmm. संस मैं एड्रेस भी बोलूंगा, हाँ जल्दी से लिख सकता है आप. जी ओके. श्री जी व्यास संस्कृत डैश संस्कृति कला केंद्र कला केंद्रम. हाँ कला केंद्रम केंद्रम, हाँ. हम्म उसके नीचे हाँ हैश डोर नंबर. डोर नंबर. हाँ ओके. हाँ हाँ. 110. 110 हाँ. कोमा हाँ 4 क्लास. आपका एड्रेस है मेरे पास वही आपका एड्रेस जो डालना है ना हाँ, यस यस, मेरा एड्रेस हाँ हाँ आपके पास है. आपका एड्रेस ओके हाँ ओके, है वही हाँ डाल दो. और ठीक है एक साइड में क्या डालना है? एक साइड में हाँ डायरेक्ट डायरेक्टर डॉक्टर डायरेक्टर एच के सुरेश आचार्य. हम्म वो आपके पास है ना, वही डाल दो आपके हाँ पास है. ओके, डॉक्टर एच के सुरेश आचार्य. हाँ. हाँ हाँ डायरेक्टर डायरेक्टर. हाँ हाँ. और दिस वन ओनली. श्री ठीक है व्यास संस्कृत संस्कृति कला केंद्र एंड क्वालिफिकेशन. ओके. हाँ You have to show the qualification also there. That is हम्म hmm, द्वैत ठीक है वेदांत. हाँ, यस. द्वैत वेदांत विद्वान. हम्म अद्वैत वेदांत विद्वान. हम्म अलंकार शास्त्र विद्वान. साहित्य शास्त्र विद्वान. हम्म नवीन न्याय हम्म शास्त्र विद्वान. हम्म हम्म ब्रैकेट कर्नाटक संस्कृत यूनिवर्सिटी. हम्म And then MA in Sanskrit, MA in Kannada, MA in history. हम्म Hmm. ठीक है PhD. पीएचडी एमए की जगह पीएचडी करना है हाँ, ओनली MA पीएचडी के. हाँ. एमए एमए इन संस्कृत कन्नड़ा हिस्ट्री एंड लास्ट पीएचडी Yes, MA in PhD in Kannada department through as well as Sanskrit. ओके Okay. And delete. ओके Or you do like that. Only MA in Sanskrit, MA in Kannada, MA in history, bracket ऐसा डाल दो, PhD. And then ओके ओके delete. PhD delete. That's all. That is enough. ठीक है MA in Sanskrit, MA in Kannada, MA in history, PhD delete. That's all. हम्म Hmm. हम्म That is enough. मैं सैंपल टाइप करके मैं आपको भेजता हूँ आप Okay. उसको अप्रूव करें आपको आपको चेंज करना हो तो बताइए मैं चेंज भी कर दूंगा Okay. फिर आपको वो साइन करके मतलब स्कैन करके फिर मुझे देना होगा मतलब प्रिंट प्रिंट तो आप Okay. करवा लेंगे Fine. ना वो तो मैं कर सकता हूँ इधर. वो ठीक है Okay. मैं बना के आपको भेजता हूँ आचार्य जी Okay. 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 थैंक यू जय. Okay. अरे ये साफ करना है.